श्री परमात्मने नमः श्री परमात्मने नमः अथ सप्तदशो अध्यायः अथ सप्तदशो सप्तदशोऽध्यायः अर्जुनवाच अर्जुनवाच येषास्त्रविधिमुत्सृज्य ये शास्त्रविधिमुत्सृज्य ये यजन्ते श्रद्धयान्विताः यजन्ते श्रद्धयान्वितः तेषाम् निष्ठा तु काकृष्ण येषां निष्ठा तु का कृष्ण सत्त्वमाहोरजस्तमः सत्त्वमाहोरजस्तमः श्रीभगवान् उवाच श्रीभगवानुवाच त्रिविधा भवति श्रद्धा त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा देहिनां सा स्वभावजा सात्त्विकी राजसि चैव सात्विकी राजसी चैव तामसी चेति तां शृणु तामसी चेति तां शृणु सत्त्वानुरूपा सर्वस्य सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धा भवति भारत श्रद्धामयोऽयम् पुरुषो श्रद्धामयोऽयम् पुरुषो यो यच्छ्रद्धः स एव सः यो यश्रद्धः स एव स यजन्ते सात्विका देवान् यजन्ते सात्विका सात्त्विकादेवान् यक्षरक्षांसि राजसः यक्षरक्षांसि राजसः प्रेतान्भूतगणांश्चान्ने प्रेतान्भूतगणाश्चान्ने यजन्ते तामसा तामसाजनः यजन्ते तामसा जनः अशास्त्रविहितम् घोरम् अशास्त्रविहितम् घोरं तप्यन्ते ये तपो जनः तप्यन्ते तपोजनः दम्भाहङ्कारसंयुक्तः दम्भाहङ्कारसंयुक्तः कामराग बलान्विताः कामराग बलान्विता कर्षयन्तः शरीरस्थम् कर्षयन्तः शरीरस्थम् भूतग्राम मचेतसः भूतग्राम मां चैवान्तः शरीरस्थम् मां चैवान्तः शरीरस्थम् तान्विद्या सुरनिश्चयान् तान् विध्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानम् यज्ञस्तपस्तथा दानम् तेषाम् भेदमिमम् शृणु तेषां भेद मिमम् ते शृणु आयुः सत्त्वबलारोग्य आयुः सत्त्वबलारोग्य सुख प्रीतिविवर्धनः सुख प्रीति विवर्धनः रस्यः स्निग्धः स्थिरावृद्ध्यः रस्याः स्निग्धः स्थिरावृद्धः आहारः सात्विकप्रियः आहारः सात्विकप्रियः प्रियः कट्वं लवणात्युष्ण कट्वं लवणात्युष्ण तीक्ष्णरूक्षविदाहिनः रूक्षविदाहिनः तीक्ष्ण रूक्षविदाहिनः दुःखशोकामयप्रदः श्रेष्ठा आहाराराजस श्रेष्ठा दुःख शोकामयप्रदः दुःख शोकामयप्रदः गतरसं यातयामम् च यत् पूति च यत्

अफलाकाङ्क्षिभिर्यज्ञो अफला विधिदृष्टो युज्यते विधि दृष्टो यष्टव्यमेवेति मनः यष्टव्यमेवेति मनः समाधाय स सात्विकः समाधाय सात्विकः अभिसन्धाय तु फलम् दम्बार्थमपि चैवयत् दम्बार्थमपि चैवयत् ईज्यते भरत श्रेष्ठ ं यज्ञं विद्धिराजसम् यज्ञम् विद्धिराजसम् विधिहीनमसृष्टान्नम् विनामसृष्टान्नम् मन्त्रहीनमदक्षिणम् दक्षिणम् श्रद्धा श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञ पूजनम् शौच पूजनम् शौचमार्जवम् ब्रह्मचर्य महिंसा च तप उच्यते शारीरम् तप उच्यते अनुद्वेग करम् वाक्यम् अनुद्वेग करम् प्रिय प्रिय स्वाध्यायाभ्यसनम् चैव स्वाध्यायाभ्यसनम् चैव वाङ्मयम् तप उच्यते मयम् तप उच्यते मनः प्रसादः सौम्यत्वम् मनः प्रसादः सौम्यत्वम् मौनमात्म विनिग्रहः मौनमात्म विनिग्रहः भावसंशुद्धिरित्

सात्विकं परिचक्षते सात्विकं परिचक्षते सत्कारमान पूजार्थं सत्कारमान पूजार्थं तपोदंभेन चैवयत् तपोदंभेन चैवयत् क्रियते तदिह प्रोक्तं क्रियते तदिह प्रोक्तं राजसंचलम ध्रुवम् राजसंचलम ध्रुवम् मूढग्राहेणात्मनो यत् मूढग्राहेणात्मनो यत् पीडया क्रियते तपः पीडया क्रियते तपः परस्योत्सादनार्थम् वा परस्योत्साधनार्थम् वा दातव्यमिति यद्दानम् दातव्यमिति देशे काले च पात्रे च देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं यत्तु प्रत्युपकारार्थं अलमुद्दिश्य वा पुनः अलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टम् दीयते च परिक्लिष्टम् तद्दानं राजसंस्मृतं तद्दानं राजसंस्मृतं अदेशकाले यद्दानम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातम् असत्कृतमवज्ञातम् तत्तामस मुदावृतम् तत्तामस मुदावृतम् ॐ तत्सदिति निर्देशो ॐ तत्सदिति निर्देशो ब्रह्मणः त्रिविधः स्मृतः ब्रह्मणः त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा यज्ञाश्च विहिताः तस्मादोमित्युदावृत्य अस्मादोमित्युदावृत्य <laughs> यज्ञदान तपः क्रियः यज्ञदान तपः क्रिया <laughs> प्रवर्तन्ते विधानोक्तः प्रवर्तन्ते विधानोक्तः सततम् ब्रह्मवादिनाम् फलम यज्ञ तप क्रिया दान क्रिया विविधा दान क्रिया विविधा क्रियंते मोक्ष कांक्षी भी क्रियंते मोक्ष कांक्षी भी सद्भावे साधुभावे च सद्भावे साधुभावे च सदिते तत् प्रयुज्यते सदिते तत प्रयुज्यते प्रशस्ते कर्मणि तथा प्रशस्ते कर्मणि तथा सच्छब्दः पार्थ युज्यते सच्छब्दः पार्थयुज्यते यज्ञे तपसिदाने च यज्ञे तपसिदाने च स्थितिः सदिति चोच्यते सदिति कर्म चैव तदर्थीयम् कर्म चैव तदर्थीयम् सदित्येवाभिधीयते अदित्येवाभिधीयते अश्रद्धया हुतम् दत्तम् अश्रद्धया हुतम् दत्तम् तपस्तप्तम् कृतम् च यत् तपस्तप्तम् कृतम् च यत् असदित्युच्यते पार्थ असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रविभागयोगो नाम सप्तदशो अध्यायः